पठ धातोः अनद्यतनभूते लङ् अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठम् अपठाव अपठाम पठ धातोः अनद्यतनभूते लङ् पठ धातोः अनद्यतनभूते लङ् अपठत् अपठताम् अपठन् अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठः अपठतम् अपठत अपठम् अपठाव अपठाम अपठम् अपठाव अपठाम पठ धातोः अनद्यतनभूते लङ् अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठम् अपठाव अपठाम